पंच परमेष्टि भगवान की, चंद्र भगवान की जय, पार्श्वनाथ भगवान की जय, आदिनाथ भगवान की जय। ओम नमः सिद्धेभ्यः श्री वीतरागाय नमः। ओम ह्रीं णमो अरिहंताणं णमो सिद्धाणं णमो आइरियाणं णमो वज्झायाणं णमो लोय सौवसाहूणं चत्तारि मंगलम् अरिहंता मंगलम सिद्धा मंगलम साहू मंगलम केवली पण्णत्तो धम्मो मंगलम चत्तारि लोगोत्तमा अरिहंता लोगोत्तमा सिद्धा लोगोत्तमा साहू लोगोत्तमा केवली पण्णत्तो धम्मो लोगोत्तमो चत्तारि शरणं पवज्यामि अरिहन्ते शरणं पवज्यामि सिद्धे शरणं पवज्यामि साहू शरणं पवज्यामि केवली पण्णत्तं धम्मं शरणं पवज्यामि। ॐ ह्रीं अनादिमूलमन्त्रेभ्यो नमः। सर्वेषां शान्तिधाराकर्तीणां दृष्टीणां श्रोत्रीणां च सर्वशान्तिं तुष्टिं पुष्टिं च कुरु कुरु। ॐ नमो अर्हते भगवते प्रक्षीणाशे दोषकलमषाय दिव्यतेजोमूर्तये नमः। श्रीशान्तिनाथाय शान्तिकराय सर्वविघ्नप्रणाशनाय सर्वरोगापमृत्युविनाशनाय सर्वपर्कच्छिद्रोपद्रवविनाशनाय सर्वक्षामडामरविनाशनाय ॐ ह्रां ह्रीं ह्रूं ह्रौं ह्रः अस्या उषा सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्रीं क्लीं अरहं अस्या उषा अनाहतविद्यायै नमो अरिहन्ताणं ह्रौं सर्वशान्तिं कुरु कुरु। ॐ आहरां श्रीह्रीं आहुरूं उह्रौं सहरः जगदावद्विनाशनाय ह्रीं श्रीशान्तिनाथाय नमः सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्रीशान्तिनाथाय अशोकतरु सत्प्रातिहार्यमण्डिताय अशोकतरु सत्प्रातिहार्य शोभनवदप्रदाय विलिव्युं बीजाय सर्वोपद्रव शान्तिकराय नमः सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्रीशान्तिनाथाय सुरपुष्पवृष्टि सत्प्रातिहार्यमण्डिताय सुरपुष्पवृष्टि सत्प्रातिहार्य शोभनपदप्रदाय विलिव्युं बीजाय सर्वोपद्रव शान्तिकराय नमः सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्रीशान्तिनाथाय दिव्यध्वनि सत्प्रातिहार्यमण्डिताय दिव्यध्वनि सत्प्रातिहार्य शोभनपदप्रदाय दिव्यं बीजाय सर्वोपद्रव शान्तिकराय नमः सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्रीशान्तिनाथाय चाम्रोत्तौलन सत्प्रातिहार्यमण्डिताय चाम्रोत्तौलन सत्प्रातिहार्य शोभनपदप्रदाय लिव्यं बीजाय सर्वोपद्रव शान्तिकराय नमः सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्रीशान्तिनाथाय सिंहासन सत्प्रातिहार्यमण्डिताय सिंहासन सत्प्रातिहार्य शोभनपदप्रदाय एकलव्यं बीजाय सर्वोपद्रव शान्तिकराय नमः सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्रीशान्तिनाथाय भामण्डल सत्प्रातिहार्यमण्डिताय। भामण्डल सत्प्रातिहार्य शोभन पदप्रदाय ज्वलुभ्यं बीजाय सर्वोपद्रव शान्तिकराय नमः सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्रीशान्तिनाथाय दुन्दुभिः सत्प्रातिहार्यमण्डिताय दुन्दुभिः सत्प्रातिहार्य शोभनपदप्रदाय सुलभ्यं बीजाय सर्वोपद्रव शान्तिकराय नमः सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्रीशान्तिनाथाय छत्रत्रय सत्प्रातिहार्यमण्डिताय छत्रत्रय सत्प्रातिहार्य शोभनपदप्रदाय लिखलभ्यं बीजाय सर्वोपद्रव शान्तिकराय नमः सर्वशान्तिं कुरु कुरु। ॐ ह्रीं श्रीशान्तिनाथाय प्रातिहाराष्टसहिताय बीजाष्टमण्डनमण्डिताय सर्वविघ्नशान्तिकराय नमः सर्वशान्तिं कुरु कुरु। ॐ ह्रीं अरहं नमो जिणाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो हि जिणाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो परमो हि जिणाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो सौवो हि जिणाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो अरन्तो हि जिणाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो कोट्ठबुद्धीडं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो बीजबुद्धीडं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो पादानुसारीणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो संभिन्नसोदाराणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो स्वयंबुद्धाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो पत्तेयबुद्धाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो बोह्यबुद्धाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो उजुमदीडं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो दशपुब्बीडं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो चौदशपुब्बीडं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो अट्ठङ्गमहानिमित्तकुशलाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो व्युविट्टिपत्ताणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो बीजाहराणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो चारणाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो पण्णश्रमणाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो आकाशगामीणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो आसीविषाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो दिट्ठिविषाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो उग्गतवाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो दित्ततवाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो तत्ततवाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो महातवाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो घोरतवाणं सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो घोरपरक् कमाणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो घोरगुणाणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो घोरगुणब्रह्मयारीणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो आमो सहिपत्ताणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो खिल्लो सहिपत्ताणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो जल्लो सहिपत्ताणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो विप्पो सहिपत्ताणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो सव्वो सहिपत्ताणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो मणबलीणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो बचिबलीणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो कायबलीणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो क्षीरसबीणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो सप्पिसबीणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो महोरसबीणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो अमियसबीणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो अक्षीणमहाणसाणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो बढ्ढमाणाणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो लोये सौवसिद्धाय दणाणं। सर्वशान्तिर्भवतु। ॐ ह्रीं अरहं नमो भयवदो महदी महावीरबढ्ढमाण बुद्धिर्षीणो चेदि। तो ॐ नमो भयवदो बढ्ढमानस्य सहस्य चक्कं जलं तं गच्छै आयासं पायालं लोयाणं भूयाणं जुए वा विवादे वा रणाङ्गणे वा थम्भणे वा मोहणे वा सौवजीवसत्ताणम् अपराजितो भवतु मे रक्ष रक्ष। तो भक्ति प्रसादात् लक्ष्मीपुरराज्यगेह पदभ्रष्टोपद्रौ दारिद्रोद्भवोपद्रौ स्वचक्रप्रचक्रोद्भवोपद्रौ प्रचण्डपवनालजलोद्भवोपद्रौ साकिनी डाकिनी भूतपिशाचकृतोपद्रौ दुर्भिक्ष व्यापार वृद्धिरहितोपद्रवाणां विनाशनं भवतु। श्री शान्तिरस्तु। शिवमस्तु। सदास्तु। जयोस्तु। सदास्तु। नित्यमारोग्यमस्तु। सदास्तु। अस्माकं परम पूज्य संत शिरोमणि आचार्य गुरुवर्षि विद्यासागमिराजस्य तच्छिष्य परम पूज्य आचार्य गुरुवर्षि समय सागमिराजस्य ससंग श्वासलाभार्थं सर्व आरिखण्डे विदेह क्षेत्रे विद्यमानं विहरमाणं च ऋषियारका श्रावक श्राविकानां संपूर्ण स्वास्थ्यलाभार्थं आरिका श्री अकम्मति स्वास्थ्यलाभार्थं। आज के प्रथम शांति अदाकर्ता श्री निर्मल कुमार जी, सुषमा जी, डॉक्टर धीरज जी, आशीष जी, पुष्पेंद्र जी आदि जैन आगरा परिवार, गुणायतन परिवार। द्वितीय शांति पुण्यार्जक श्री विजय संगीता जी सागर से, अंकुश जी, आकांक्षा राजन, कियारा जैन अमेरिका से सापरिवार, श्री नरेंद्र जी जैन, कैलाश जी, राकेश जैन, लोकेश जैन, प्रमोद जैन छिंदवाड़ा, परासिया, जुन्नार देव परिवार, जय कुमार जी घनसौर जिला सिवनी से सापरिवार, श्री संतोष कुमार जी, शुभम जी करित, सम्यक जैन, समकित जैन बंडा सागर से सापरिवार, श्री श्वेता जी के स्वास्थ्य लाभ हेतु विशाल जैन छिंदवाड़ा से सापरिवार, श्री सुषमा दी जी के माँ सूरज बाई जी के स्वास्थ्य लाभ हेतु सापरिवार, श्री बीसी जैन जबलपुर से सापरिवार, श्री पदम कुमार जी, सौरभ जी सक्षम, श्रीमती मीना, श्रीमती अंशिका संस्तुति जैन अशोकनगर से शाह परिवार, श्री सुभाष जी जैन, श्री नंदलाल जैन, श्री वीरेंद्र जैन गुणायतन परिवार शाह परिवार, श्री कोलकाता से सुनिर्मल जी, नर्मदा देवी जी, अजय रिंकू, अरविंद विकी कोसाक, लवन्या भव्या, तक्ष चूड़ीवाल परिवार अर्जुन ने वैवाहिक वर्षगांठ के उपलक्ष्य शांतियाँ कराने का सौभाग्य प्राप्त किया। सागर से श्री नाथूराम जी, श्रीमती सुधा जी की वैवाहिक वर्षगांठ के उपलक्ष्य पर शाह परिवार, रुड़की से अनिल जी, वीणा जी जैन की वैवाहिक वर्षगांठ के उपलक्ष्य पर शाह परिवार, शिवहरा से प्रतिमान कुमार जी, साधना जी जैन शाह परिवार, कोलकाता से संस्थापक श्री दीपचंद जी, श्री सरला देवी जी छाड़वा जी की वैवाहिक वर्षगांठ के उपलक्ष्य पर शाह परिवार, मुजफ्फरनगर से योगेंद्र कुमार, श्रीमती राजरानी जी के वैवाहिक वर्षगांठ के उपलक्ष्य पर शाह परिवार, कन्नौज से श्रीमती निर्मला जी, रामेंद्र जैन जी के वैवाहिक वर्षगांठ के उपलक्ष्य पर रूपाली आशीष जैन शाह परिवार, गुना से श्रीमती संध्या अशोक KR Jain वैवाहिक वर्षगांठ के उपलक्ष्य पर शाह परिवार, पटना से श्रीमती अंजना अशोक कुमार जी के वैवाहिक वर्षगांठ के उपलक्ष्य पर वैभव जैन, तृप्ति अंशु जैन शाह परिवार, चंद्रवतीगंध इंदौर से सपन श्रीमती दीपिका जैन वैवाहिक वर्षगांठ के उपलक्ष्य पर शाह परिवार, अम्बाला से विमल कुमार सुनीता जी के वैवाहिक वर्षगांठ के उपलक्ष्य पर शाह परिवार, इंदौर से श्रीमती शालिनी जी के जन्मदिन के उपलक्ष्य पर शाह परिवार, दमोह से अरुण जी सिंघई जन्मदिन के उपलक्ष्य पर शाह परिवार, भिवंडी से कमल जी जैन जन्मदिन के उपलक्ष्य पर शाह परिवार, कटनी से सुभाष जी सिंघई जन्मदिन के उपलक्ष्य पर शाह परिवार, नोएडा से दिनीता जी के जन्मदिन के उपलक्ष्य पर शाह परिवार, बदायूं से अक्षय जी जौहरी पुत्र संजीव जौहरी शाह परिवार, उदयपुर से श्री नंदलाल जी गदिया, श्रीमती ललिता जी गदिया जी की पुण्य स्मृति में प्रेरणा जी, हंसा जैन, अनु जैन शाह परिवार, स्वास्थ्य लाभ हेतु बदायूं से संजीव जी जौहरी, दिल्ली से अरुण समीर जैन, सैपुरा बिटौनी श्रीमती ऋचा जी के स्वास्थ्य लाभ हेतु। तुष्टिरस्तु सदास्तु पुष्टिरस्तु सदास्तु समृद्धिरस्तु सदास्तु कल्याणमस्तु सदास्तु सुखमस्तु सदास्तु अभिवृद्धिरस्तु सदास्तु दीर्घायुरस्तु सदास्तु कुलगोत्रधनानि सदा सन्तु सदास्तु सद्धर्म श्रीबल आयु आरोग्य ऐश्वर्य विवृद्धिरस्तु सदास्तु। ओम ह्रीं अरहं नमो संपूर्ण कल्याण मंगल रूप मोक्ष पुरुषार्थश्च भवतु। संपूजकानां प्रतिपालकानां तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्तिं भगवान् जिनेन्द्र, करोतु शान्तिं भगवान् जिनेन्द्र, करोतु शान्तिं भगवान् जिनेन्द्र। बोले श्री शांतिनाथ भगवान की जय। छत्र लीजिएगा। ॐ ह्रीं जगच्छान्त्यर्थमष्टप्रातिहारमध्ये छत्रत्रयं स्थापयामि। कुन्दावदात् चलचामर चारुशोभं विभ्राजते तव वपुः कलधौतकान्तम् उद्य शशाङ्क शुचिनिर्झरवारिधारो मुच्चैष्टटं सुरगिरेरिव सातकोम्भम्। ॐ ह्रीं आरोग्यार्थमष्टप्रातिहारमध्ये चामर स्थापयामि। सभी लोग अच्छे नमस्तु कर लेंगे भगवान को। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ, तुभ्यं नमः क्षितितलामलभूषणाय, तुभ्यं नमस्त्रिजगतः परमेश्वराय, तुभ्यं नमो जिनभवोदधिशोषणाय। नमोस्तु भगवन्, नमोस्तु भगवन्, नमो।